नमस्काराः मित्राणि। अद्य कतिपयदिवसानाम् अन्तरालेन पुनः एकवारं सिद्धान्तकौमुद्याः द्वादिप्रकरणस्य पाठः प्रारभ्यते। अद्य 3अधिकशततमः पाठः अस्ति। विगते 2अधिकशततमे पाठे घिणि घोणि घृणि ग्रहणे एतेषां धातूनां रूपाणि उक्तानि। ततः अग्रे अद्य घूर्ण घूर्ण भ्रमणे इत्यारभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। गुणधातुः घूर्णधातुश्च भ्रमणे अर्थे वर्तेते। गुणधातोः एव गुणः इति प्रातिपदिकं भवति। गुणाक्षरन्यायः अस्ति। स हि वक्र गत्या भ्रमति। गुणः वक्रतया भ्रमति। एतौ धातु आत्मनेपदिनौ स्तः। उक्तं पूर्वम्। अनुदात्तेतः सन्ति कम्यन्ताः 10 धातवः। घिणि धातुम् आरभ्य कमुकान्तौ इति धातुं यावत् 10 धातवः अनुदात्तेतः सन्ति। अनुदात्तेत्वात् आत्मनेपदिनौ भवन्ति। अतः गुणधातोः रूपं 10 लकारेषु एवं प्रकारेण भवति। गुणधातुः लघुपदः अस्ति। लघुपदत्वात् शपि परे उपधा गुणो भवति। उकारस्य ओकारः। अतः लटि घोणते, लिटि जुघुणे। सर्वं रूपं वक्तव्यं। लिटि लकारे जुघुणे जुघुणाते जुघुणिरे जुघुणिषे जुघुणाते जुघुणिद्वे जुघुणे जुघुणिवहे जुघुणिमहे। लुटि घोणिता घोणितारौ घोणितारः घोणितासे घोणितासाते घोणिताद्वे घोणिताहे घोणितास्वहे घोणितास्महे। लृटि घोणिष्यते घोणिष्यते घोणिष्यन्ते घोणिष्यसे घोणिष्येते घोणिष्यद्वे घोणिष्ये घोणिष्यावहे घोणिष्यामहे। लोटि घोणतां घोणेतां घोणन्तां घोणस्व घोणेतां घोणध्वं घोणै घोणावहै घोणामहै। लङि अघोणत अघोणेताम् अघोणन्त अघोणथाः अघोणेताम् अघोणध्वम् अघोणे अघोणावहि अघोणामहि। विधिलिङि घोणेत घोणेयातां घोणेरन् घोणेथाः घोणेयातां घोणेध्वम् घोणेया घोणेवहि घोणेमहि। आशीर्लिङि घोणिशिष्ट घोणिशीयास्तां घोणिशीरन् घोणिशिष्ठाः घोणिशीयास्तां घोणिशीध्वम् घोणिशीय घोणिशीवहि घोणिशीमहि। लुङि अघोणिष्ठ अघोणिषाताम् अघोणिषत अघोणिष्ठाः अघोणिषाताम् अघोणिध्वम् अघोणिध्वम् अघोणिषि अघोणिष्वहि अघोणिष्महि। लृङि अघोणिष्यत अघोणिष्येताम् अघोणिष्यन्त अघोणिष्यथाः अघोणिष्येताम् अघोणिष्यध्वम् अघोणिष्ये अघोणिष्यावहि अघोणिष्यामहि। एवमेव घूर्णधातोः रूपाणि। घूर्णधातोः प्रयोगः अपि भ्रमणे अर्थे भवति। किं कवेस्तेन काव्येन किं बाणेन धनुष्मतः
परस्य हृदये लग्नं न घूर्णयति यच्छिरः। घूर्णयति अस्य धातोः प्रयोगः वर्तते। घूर्णयति भ्रामयति। अर्थः ज्ञायते? किं कवेस्तेन काव्येन, कवेः या कृतिः काव्यं, तेन काव्येन किं किं प्रयोजनम्, अर्थात तत् काव्यं निरर्थकं। किं काण्डेन अथवा बाणेन धनुष्मतः, धनुर्धरस्य तेन बाणेन किं नास्ति किमपि प्रयोजनं, निरर्थकं। कीदृशं काव्यं निरर्थकं, कीदृशः बाणः निरर्थकः उच्यते उत्तरार्धे। परस्य हृदये लग्नं न घूर्णयति यच्छिरः। यत् कवेः काव्यं परस्य श्रोतुः पठितुः, यह काव्यं शृणोति, यह काव्यं पठति, तस्य शिरः यदि आनंदेन काव्य रसेषु निमज्जनेन जनितः यः आनन्दः परमानन्दः, तेन यदि शिरः न भ्रमति, आहा कीदृशं मनोहरं काव्यं, यदि तादृशं काव्यं नास्ति तर्हि किं तेन काव्येन, निरर्थकं तत् काव्यं। तदेव काव्यं सार्थकं यत् पठित्वा पाठकः श्रुत्वा श्रोता काव्यानन्दरसे निमग्नः शिरः घूर्णयति। तथैव धनुर्धरस्य तेन बाणेन किं, यह बाणः परस्य, अत्र परशब्दः शत्रुबोधकः। पूर्वं परशब्दः परस्य अन्यस्य अर्थात् श्रोतुः पठितुः इत्यर्थबोधकः। अत्र परशब्दः शत्रुबोधकः। योद्धा बाणप्रहारं कस्य उपरि करोति? शत्रोः उपरि, शत्रोः वक्षसि बाणेन प्रहरति। तो धनुर्धरस्य सः बाणः सार्थकः, बाणप्रहारः स एव सार्थकः यः परस्य शत्रोः हृदये लग्नं विद्धं सत् तस्य शत्रोः शिरः मोहेन न भ्रामयति न घूर्णयति। स बाणः व्यर्थः, स एव बाणः सार्थकः यत् शत्रोः हृदये विद्धः सन् तस्य शिरः मोहेन घूर्णयति। तत्र घूर्णयति इति प्रयोगः वर्तते, घूर्ण भ्रमणे। अस्य धातोः रूपाणि लटि घूर्णते, लिटि जुघूर्णे, लुटि घूर्णिता, दृटि घूर्णिष्यते, लोटि घूर्णतां, लङि अघूर्णत, विधिलिङि घूर्णेत, आशीर्लिङि घूर्णिशिष्ट, लुङि अघूर्णिष्ट, लिङि अघूर्णिष्यत। एवं धातुद्वयस्य रूपम् उक्तम्। अग्रे अस्ति किं पंक्तिरस्ति, इमौ तुदादौ परस्मैपदिनौ। गुणधातुः घूर्णधातुश्च तुदादौ अपि पठितौ स्तः।
अर्थः तत्रापि स एव अत्र इमौ आत्मनेपदिनौ स्तः तत्र परस्मैपदिनौ स्तः इति भेदः अस्ति। किञ्च तुदादौ विकरणः शः भवति तस्य पिद् भिन्नतया सार्वधातुकमपित् इति ङित्वात् तस्मिन् परे उग्धा गुणो न भवति। अतः गुणधातोः लटि रूपं भवति घुणति, अत्र रूपम् अस्ति घोणति, अयं भेदः अस्ति। घूर्णधातोस्तु केवलम् आत्मनेपद परस्मैपद भेदः, अत्र घूर्णते तत्र घूर्णति। पण व्यवहारे स्तुतौ च पण धातुः वर्तते णकारान्त अर्थद्वये। एकः अर्थः व्यवहारः आदानप्रदानं यद्भवति वस्त्वादीनां परस्परं यत् आदानप्रदानं भवति, किञ्चित् दीयते किञ्चित् अदीयते, सः व्यवहारः। वणिजां ग्राहकाणां च मध्ये व्यवहारो भवति। अन्येपि व्यवहाराः भवन्ति, आदानप्रदानात्मकः एव व्यवहारो न भवति। परस्परं गमनादिकं वचनानाम् आदानप्रदानादिकं उपवेशनादिकं भोजनादिकम् अपि व्यवहारो भवति। व्यवहारे अर्थे वर्तते पण धातुः। व्यवहरति इत्यस्मिन् अर्थे पणते इति प्रयोगः। किञ्च स्तुतौ अपि अर्थद्वयं वर्तते पण धातोः, व्यवहारे स्तुतौ च स्तौति इत्यस्मिन् अर्थे अपि अयं पण धातुः वर्तते, अर्थद्वयम् अस्ति। अग्रे उक्तं पन च, पन अयं धातुरपि वर्तते। कस्मिन् अर्थे वर्तते? अयम् अर्थद्वये न वर्तते, अपितु स्तुतौ अर्थे वर्तते। पन च, पन धातुः स्तुतौ अर्थे एव वर्तते। उक्तं ग्रन्थे पंक्तिरस्ति स्तुतौ इत्येव संबध्यते पन च इत्यत्र पण व्यवहारे स्तुतौ इति वाक्यात् स्तुतौ अयमेव शब्दः आकृष्यते, व्यवहारे इति शब्दः न आकृष्यते। अतः पन धातुः एकस्मिन्नेव अर्थे, कस्मिन् अर्थे? स्तुतौ अर्थे विद्यते, न तु व्यवहारे अर्थे। पण धातुः द्वयोः अर्थयोः वर्तते, अयं पन धातुः एकस्मिन्नेव स्तुतौ एव अर्थे विद्यते। अयं भेदः अस्ति द्वयोः धातोर्मध्ये। तत्र हेतुः कः? कस्मात् कारणात् पन धातुः व्यवहारार्थको न भवति, स्तुत्यर्थकः एव उच्यते। तत्र हेतुः दीयते पृथङ् निर्देशात्। यदि पण धातुः यथा द्व्यर्थकः तथैव पन धातुः अपि द्वयोः अर्थयोः स्यात्, तर्हि पृथक् पाठः न करणीयः भवेत्, अपितु पण पन व्यवहारे स्तुतौ च एतादृशः पाठः कर्तव्यः स्यात्। तेन द्वौ अपि धातु द्वयोः अपि अर्थयोः स्याताम्, किन्तु तथा न कृतं। किं कृतं? पण व्यवहारे स्तुतौ च इति पृथक् पाठः कृतः, पुनश्च पन च इति पृथक् पाठः कृतः। स्वयं पृथक् पाठः किमर्थः? एतदर्थ एव यत् पन धातुः स्तुतौ एव अर्थे प्रयुज्यते, न तु व्यवहारे अर्थे इति अर्थभेदार्थम् एव पन इत्यस्य पृथक्तया पाठः कृतः वर्तते, पृथङ् निर्देशात्। पनि साहचर्यात्
पणेरपि स्तुतौ एव आय प्रत्यय। अभ्याम धातुभ्याम स्वार्थे आय प्रत्ययो भवति। सूत्रम् उक्तं प्राक्। किमस्ति सूत्रम्? गुपु धूप विच्छी पणि पनिभ्य आय। गुप धातोः आय प्रत्ययो भवति। रूपाणि उक्तानि गोपायति। धूप धातोः आय प्रत्ययो भवति धूपायति। तथैव पण धातोः अपि आय प्रत्ययो भवति। एवं पन धातोरपि आय प्रत्ययो भवति। द्वाभ्यां धातुभ्यां आय प्रत्ययो भवति। द्वयोः पाठः वर्तते सूत्रे। गुपु धूप विच्छी पणि पनिभ्य आयः। आभ्यां द्वाभ्यां धातुभ्याम् आयः प्रत्ययो भवति, परन्तु तत्र इदं ध्यातव्यं यत् पन धातुः एकस्मिन्नेव अर्थे अस्ति। कस्मिन् अर्थे? स्तुतौ अर्थे। अतः पन धातोः स्तुतौ अर्थे आय प्रत्ययो भवति। यथा पन धातोः स्तुतौ अर्थे आय प्रत्ययो भवति तथैव पण धातोरपि स्तुतौ एव अर्थे आय प्रत्ययो भवति इति ज्ञातव्यम्, न तु व्यवहारे अर्थे। अत्र को हेतुः? यदा पण धातोः व्यवहारः अपि अर्थः स्तुतिः अपि अर्थः अस्ति तदा द्वयोः अपि अर्थयोः आय प्रत्ययः किमर्थं न भवति? स्तुतौ एव अर्थे भवति इति उक्तं, व्यवहारे अर्थे न भवति इति उक्तं। तत्र किं कारणं? तत्र कारणम् अपि दीयते। पनिसाहचर्यात् पणेरपि स्तुतौ एव आय प्रत्ययः। पनिसाहचर्यात् इति कारणं प्रदत्तम्। सदृशयोरेव सहचरणं भवति, न सदृशयोः। सहचरणं कयोः भवति? यौ सदृशौ भवतः, समानशीलौ भवतः। रामलक्ष्मणयोः सहचरणं भवति। तत्र भवान् लक्ष्मणः शेषावतारः रामम् अनुगच्छति। रामः वनं गच्छति तर्हि लक्ष्मणः अपि तम् अनुगच्छति, समानशीलत्वात्। राम रावणयोः सहचरणं न भवति। रावणेन सह रामः सहचरणं न करोति। तस्मात् तयोः मध्ये असादृश्यात्। एकः आचारवान्, अपरः आचारहीनः। एकः सर्वासु स्त्रीषु मातृत्वदृष्टिवान्, अपरः सर्वासु स्त्रीषु दृष्टिदोषवान्। भेदः अस्ति। एकः अहङ्कारशून्यः, अपरः परमः अहङ्कारवान्। असादृश्यं वर्तते, अतः तयोः सहचरणं न भवति। अत्र सूत्रे गुपु धूप विच्छी पणि पनिभ्य आय इत्यत्र पणि पनि अनयोः सहचरणम् अस्ति, सहपाठः अस्ति। तेन यादृशः पन धातुः यदर्थकः तादृशः एव पण धातुरपि ग्राह्यः इति सूच्यते। सहपाठेन इदं ज्ञाप्यते यत् पन धातुः यदर्थकः, किमर्थकः? स्तुत्यर्थकः। तस्मादेव आय प्रत्ययो भवति। तस्य तु व्यवहारः अर्थो नास्ति। तथैव पण धातुः यद्यपि व्यवहारार्थकः तथापि व्यवहारार्थकात् तस्मात् आय प्रत्ययो न भवति। पनिसाहचर्यात् स्तुत्यर्थकादेव पण धातुः
आय प्रत्ययो भवति। अवगतः अर्थः? पनिशाचर्यात् पणेः अपि धातोः स्तुत्यर्थकात् एव भवति आय प्रत्ययः, न तु व्यवहारार्थकात्। व्यवहारे अर्थे केवलस्य पण धातोः प्रयोगो भवति। स्तुतौ अर्थे आय प्रत्ययान्तस्य प्रयोगो भवति। अर्धातुकेषु लकारेषु आय प्रत्यया भावेपि प्रयोगो भवति, तत्र विकल्पेन विधानात्। व्यवहारे तु अतः पूर्वं व्यवहारे अर्थे पण धातोः रूपाणि उच्यन्ते। व्यवहारे तु पणते, पेणे, पणिता इत्यादि आय प्रत्यय विरहितस्यैव केवलस्य पण धातोः प्रयोगो भवति व्यवहारे अर्थे। पण धातोः लटि पणते, पणेते, पणन्ते, पणसे, पणेते, पणद्वे, पणे, पणावहे, पणामहे इति प्रयोगः। लिटि एत्वाभ्यास लोपेन पेणे, पेणाते, पेणिरे, पेणिषे, पेणाते, पेणिद्वे, पेणे, पेणिवहे, पेणिमहे। लुटि पणिता, पणितारौ, पणितारः, पणितासे, पणितासाते, पणिताद्वे, पणिताहे, पणितास्महे, पणितास्महे। लृटि पणिष्यते, पणिष्येते, पणिष्यन्ते, पणिष्यसे, पणिष्येते, पणिष्यद्वे, पणिष्ये, पणिष्यावहे, पणिष्यामहे। लङि अपणत, अपणेताम, अपणन्त, अपणथा, अपणेथाम, अपणध्वम, अपणे, अपणावहि, अपणामहि। विधिलिंगि पणेत, पणेयाताम, पणेरन, पणेथा, पणेयाथाम, पणेध्वम, पणेय, पणेवहि, पणेमहि। आशीर्लिंगि पणिशिष्ट, पणिशीयास्ताम, पणिशीरन, पणिशिष्ठाः, पणिशीयास्थाम, पणिशीध्वम, पणिशीय, पणिशीवहि, पणिशीमहि। लुङि अपणिष्ट, अपणिशाताम, अपणिशत, अपणिष्ठाः, अपणिशाथाम, अपणिध्वम, अपणिध्वम, अपणिषि, अपणिष्महि, अपणिष्महि। लृङि अपणिष्यत, अपणिष्येताम, अपणिष्यन्त, अपणिष्यथाः, अपणिष्येताम, अपणिष्यध्वम, अपणिष्ये, अपणिष्यावहि, अपणिष्यामहि। एते प्रयोगाः एतानि रूपाणि व्यवहारे अर्थे उक्तानि। स्तुतौ अर्थे भवति आय प्रत्ययः। स च सार्वधातुकेषु लकारेषु नित्यं भवति, आर्धातुक विवक्षायां विकल्पेन भवति। अतः आर्धातुकेषु लकारेषु प्रयोगद्वयम्। आय प्रत्ययान्तस्य एकः प्रयोगः, आय प्रत्ययाभावे केवलस्यापि प्रयोगः। अग्रे उक्तं पंक्तिरस्ति पणिता इत्यादि इत्यग्रे। स्तुतौ अनुबन्धस्य केवले चरितार्थत्वात् आय प्रत्ययान्तात् न आत्मनेपदम्। पणधातुः आत्मनेपदी वर्तते अनुदात्तत्वात्, किन्तु यदा पणधातोः स्तुतौ अर्थे आय प्रत्ययो भवति गुपुधूप विच्छि पणिपनिभ्याय इति सूत्रेण, तदा पणाय इति धातुः भवति। अस्मात् पणाय धातोः आत्मनेपदं न भवति, किन्तु परस्मैपदम् एव भवति। आय प्रत्ययान्तात् धातोः परस्मैपदम् एव भवति, न तु आत्मनेपदं भवति। किमर्थं न भवति आत्मनेपदम्? आय प्रत्ययान्तात् आत्मनेपदं किमर्थं न भवति? यदा पणधातुः अनुदात्तेत् अस्ति तदा अनुदात्तेत्वस्य फलं तु आत्मनेपद विधानमेव अस्ति। तर्हि आत्मनेपदं कथं न भवति? उच्यते अनुदात्तेत्वं यदस्ति तस्य यत् फलम् आत्मनेपद विधानं तद्
भवति आय प्रत्यय भावे आर्धातुकेषु लकारेषु विकल्पेन भवति आय प्रत्ययः अतः आय प्रत्यय भावे केवलस्य प्रयोगे तत्र आत्मनेपदं भवति तत्र आत्मनेपद विधानेन अनुदात्तत्वं चरितार्थं फलीभूतं संजातं सफलम् अस्ति अतः आय प्रत्ययान्तात् आत्मनेपदं न भवति किन्तु शेषात् कर्तरि परस्मैपदम् इत्यनेन परस्मैपदम् एव भवति आय प्रत्ययान्तात् परस्मैपदम् आय प्रत्ययाभावे आर्धातुक लकारेषु आत्मनेपदम् इत्येवं प्रकारेण व्यवस्था ज्ञातव्या आय प्रत्यये धातुः अस्ति पणाय तस्मात् धातुः लटि तिपि शपि अतो गुणे इति पररूपे आय प्रत्ययः अकारान्तः अस्ति आय प्रत्ययस्य अन्त्यः यः अकारः तस्य अकारस्य शपः अकारेण सह अतो गुणे इति पररूपं भवति किं रूपं जायते पणायति पणायति पणायतः पणायन्ति पणायसि पणायथः पणायथ पणायामि पणायावः पणायामः अत्र तु नित्यम् आय प्रत्ययः अस्ति लिटि लकारे लिट् लकारः आर्धातुक संज्ञकः अस्ति लिट् च लिडादेशस्तिङ् आर्धातुक संज्ञः स्यात् अतः तद्विवक्षायाम् आय प्रत्ययो भवति विकल्पेन आय प्रत्यय पक्षे पणाय इति धातुः स च अनेकाच् संजातः अतः तस्मात् तस्य अनेकाच् अहं वक्तव्यः इति लिटि परे अहं प्रत्ययो भवति अहं प्रत्यये कृते पणाय अहम् आर्धातुकम् अस्ति तस्मिन् परे अकारस्य अतो लोपः इति लोपो भवति वर्ण सम्मेलने पणायाम् आमन्तात् परस्य लिटः लुक् भवति आमः ततः पणायाम् इति आमन्तात् क्रेलिट् होलिट् असलिट् इत्येतेषां त्रयाणाम् अनुप्रयोगो भवति क्रेलिट् इत्यनुप्रयोगे पणायां चकार भूलिट् इत्यनुप्रयोगे पणायां बभूव अश्लिट् इत्यनुप्रयोगे पणायाम् आस विधानि रूपाणि जातानि किंच आय प्रत्ययाभावे पण धातोः लिटि लकारे आत्मनेपदे केवलात्तु आत्मनेपदं भवति आत्मनेपदे रूपाणि भवन्ति पेणे पेणाते पेणिरे पेणिषे पेणाते पेणिद्वे पेणे पेणिवहे पेणिमहे एवं लुटि आय प्रत्यय पक्षे पणायिता पणायितारौ पणायितारः पणायितासि पणायितास्तः पणायितास्त पणायितास्मि पणायितास्मः पणायितास्मः आय प्रत्ययाभावे पणिता पणितारौ पणितारः पणितासे पणितासाते पणिताद्वे पणिताहे पणितास्महे पणितास्महे लिटि आय प्रत्यय पक्षे पणायिष्यति पणायिष्यतः पणायिष्यन्ति पणायिष्यसि पणायिष्यतः पणायिष्यतः पणायिष्यामि पणायिष्यावः पणायिष्यामः आय प्रत्ययाभावे पणिष्यते पणिष्यते पणिष्यन्ते पणिष्यसे पणिष्यद्वे पणिष्ये पणिष्यावहे पणिष्यामहे लोटि सार्वधातुकत्वात् नित्यम् आयः भवति तत्र पणायतु पणायतात् पणायतां पणायन्तु पणाय पणायतात् पणायतं पणायत पणायानि पणायाव पणायाम लङि अपणायत अपणायताम् अपणायन् अपणाय अपणायतम् अपणायत अपणायम् अपणायाव अपणायाम विधिलिङ्गि पणायेत् पणायेतां पणायेयुः पणाये पणायेतं पणायेत पणायेयं पणायेव पणायेम आशीर्लिङ्गि आय प्रत्ययः विकल्पेन भवति आय प्रत्यय पक्षे पणाय्यात् पणाय्यास्तां पणाय्यासु पणाय्याः पणाय्यास्तं पणाय्यास्त पणाय्यासं पणाय्यास्म पणाय्यास्म आय प्रत्ययाभावे पणिशिष्ट पणिशीयास्तां पणिशीरन् पणिशिष्ठाः पणिशीयास्तां पणिशीत्वं पणिशीय पणिशीवहि पणिशीमहि लुङि आय प्रत्यय पक्षे पणाय धातोः रूपाणि अपणायित अपणायिष्टाम अपणायिषु अपणायिः अपणायिष्टम अपणायिष्ट
अपणायिषम अपणायिष्व अपणायिष्म। आय प्रत्ययाभावे अपनिष्ठ अपनिषाताम अपनिषत अपनिष्ठा अपनिषाताम अपनिध्वम अपनिषि अपनिष्महि अपनिस्महि। दृङि आय प्रत्यये अपणायिष्यत अपणायिष्यताम अपणायिष्यन् अपणायिष्यः अपणायिष्यतम अपणायिष्यत अपणायिष्यम अपणायिष्याव अपणायिष्याम। आय प्रत्यया भावे अपनिष्यत अपनिष्येताम अपनिष्यन्त अपनिष्यथा अपनिष्येताम अपनिष्यध्वम अपनिष्ये अपनिष्यावहि अपनिष्यामहि। एतानि रूपाणि संजातानि एवमेव पनधातोः अपि रूपाणि भविष्यन्ति स्तुतौ अर्थे। केवलं णकार नकारयोः भेदः अस्ति। एकत्र णकारः अपरत्र नकारः। अन्यानि सर्वाणि रूपाणि समानानि एव भवन्ति। भवतु अग्रिमे पाठे पनधातोः अपि रूपाणि वक्ष्यन्ते। अद्य अत्रैव विरामो विधेयः। ओम शान्ति शान्ति शान्ति।